नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतौ 62-63तम श्लोकौ अहमत्र पठामि। ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। श्लोकयोः पदच्छेदौ ध्यायतः विषयान् पुंसः सङ्गः तेषु उपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधः अभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति। अनन्तरं श्लोकयोः अस्य अन्वयश्च विषयान् ध्यायतः पुंसः तेषु सङ्गः उपजायते सङ्गात् कामः सञ्जायते कामात् क्रोधः अभिजायते सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति। अथ श्लोकयोः अस्य सारांशः च अहं पठामि, भवन्तः शृण्वन्तु। शब्दादिविषयविशेषान् चिन्तयन् पुरुषः तेषु विषयेषु आसक्तिः प्रीतिश्च जायते आसक्तेः प्रीतेश्च तृष्णा आशा समजायते कामात् क्रोधं च जायते क्रोधात् अविवेकः अज्ञानं जायते अविवेकात् बुद्धिभ्रमः बुद्धिभ्रमात् बुद्धिनाशः बुद्धिनाशात् सम्पूर्णनाशं च सम्भवति।